चतुर्विंशः सुग्रीवताराश्वासनम् ताम् त्वश्रुवेगेन दुरासदेन त्वभिप्लुताम् शोकमहार्णवेन पश्यंस्तदा वाल्यनुजस्तरस्वी भ्रातुर्वधेन प्रतिमेन देपे सबाष्पूर्णेन मुखेन वीक्ष्य क्षणेन निर्विण्णमना मनस्वी जगाम रामस्य शनैः समीपम् भृत्यैर्वृतः सम्परिदूयमानः सतम् समासाध्य गृहीत चापम् उदात्तमाशीविषतुल्यबाणम् यशस्विनम् लक्षणलक्षिताङ्गम् अवस्थितम् राघवमित्युवाच यथा प्रतिज्ञातमिदम् नरेन्द्र कृतम् त्वया दृष्टफलम् च कर्म ममाद्य भोगेषु नरेन्द्र पुत्र मनोनिवृत्तम् सह जीवितेन अस्याम् महिष्याम् तु भृशम् रुदत्याम् पुरे च विक्रोशति दुःखतप्ते हते ग्रजे संशयितेऽङ्गदे च न राम राज्ये रमते मनो मे क्रोधादमर्षादतिविप्रदर्शात् भ्रातुर्वधो मेऽनुमतः पुरस्तात् हते त्विदानीम् हरियूतपेऽस्मिन् सुतीव्रमिक्ष्वाकुकुमारतप्ये श्रेयोध्यमन्ये मम शैलमुख्ये तस्मिन्निवासश्चिरमृष्यमूके यथा तथा वर्तयत स्ववृत्त्या नेमम् निहत्य त्रिदिवस्य लाभः न त्वाम् जिघांसामि चरेति यन्मामयम् महात्मा मतिमानुवाच तस्यैव तद्रामवचोऽनुरूपम् इदम् पुनः कर्म च मेऽनुरूपम् भ्राता कथम् नाम महागुणस्य भ्रातुर्वधम् राघव रोचयेत् राज्यस्य दुःखस्य च वीरसारम् न चिन्तयन् कामपुरस्कृतः सन् वधो हि मे मतो नासीत् स्वमहात्म्या व्यतिक्रमात् ममासीद् बुद्धिदौरात्म्यात् प्राणहारी व्यतिक्रमः द्रुमशाखावभग्नोऽहम् मुहूर्तम् परिनिष्ठनन् सान्त्वयित्वा त्वनेनोक्तः न पुनः कर्तुमर्हसि भ्रातृत्वमार्यभावश्च धर्मश्चानेन रक्षितः मया क्रोधश्च कामश्च कपित्वम् च प्रदर्शितम् अचिन्तनीयम् परिवर्जनीयम् अनीप्सनीयम् स्वनवेक्षणीयम् प्राप्तोऽस्मि पाप्मानमिमम् वयस्य भ्रातुर्वधात्वाष्ट्रवधा दिवेन्द्रः पाप्मानमिन्द्रस्य महीजलम् च वृक्षाश्च कामम् जगृहुस्त्रियश्च को नाम पाप्मानमिमम् क्षमेत शाखामृगस्य प्रतिपत्तुमिच्छन् नार्हामि सम्मानमिमम् प्रजानाम् न यौवराज्यम् कुत एव राज्यम् अधर्मयुक्तम् कुलनाशयुक्तम् एवंविधम् राघव कर्म कृत्वा पापस्य कर्तास्मि विगर्हितस्य क्षुद्रस्य लोकापकृतस्य चैव शोको महान् मामभिवर्ततेयम् वृष्टेर्यथा निम्नमिवाम्बुवेगः सोदर्यघातापरगात्रवालः सन्तापहस्ताक्षिशिरो विषाणः येनो मयो मामभिहन्ति हस्ती दृप्तो नदीकूलमिव प्रवृद्धः अम्होपतेदम् नृवरा विषह्यम् निवर्तते मे हृदि साधुवृत्तम् विवर्णमग्नौ परितप्यमानम् इष्टम् यथा राघवजातरूपम् महाबलानाम्
इदं कुलं राघवमन्निमित्तं अस्यांगदस्यापि च शोकतापात् अर्धस्थितप्राणमितीव मन्ये सुतस्सु लभ्यस्सु जनस्सु वश्यः कुतस्सु पुत्रः सदृशोऽङ्गदेन न चापि विद्येत स वीरदेशः यस्मिन् भवेत् सोदरसन्निकर्षः यद्यङ्गदो वीरवराध्य जीवेत् जीवेच्च माता परिपालनार्थं विना तु पुत्रं परितापदीना तारा न जीवेदिति निश्चितं मे सोऽहं प्रवेक्ष्याम्यतिदीप्तमग्निं भ्रात्रा च पुत्रेण च सख्यमिच्छन् इमे विचेष्यन्ति हरिप्रवीराः सीतां निदेशे तव वर्तमानाः कृत्स्नं तु ते सेत्स्यति कार्यमेतत् मय्यप्रतीते मनुजेन्द्रपुत्र कुलस्य हन्तारमजीवनार्हं रामानुजानीहि कृतागसं माम् इत्येवमार्तस्य रघुप्रवीरः श्रुत्वा वचो वाल्यनुजस्य तस्य सञ्जात बाष्पपरवीरहन्ता रामो मुहूर्तं विमना बभूव तस्मिन् क्षणे भीक्ष्णमवेक्ष्यमाणः क्षितिक्षमावान् भुवनस्य गोप्ता रामो रुदन्तीं व्यसने निमग्नां समुत्सुकः सोऽथ ददर्श तारां तां चारुनेत्रां कपिसिंहनाथं पतिं समाश्लिष्य ददाशयानाम् उत्थापयामासुरदीनसत्त्वां मन्त्रिप्रधाना कपिवीरपत्नीं सा विस्फुरन्ती परिरभ्यमाणा भर्तुः सकाशादपनीयमाना ददर्श रामं शरचापपाणिं स्वतेजसा सूर्यमिव ज्वलन्तं सुसंवृतं पार्थिवलक्षणैश्च तं चारुनेत्रं मृगशापनेत्रा अदृष्टपूर्वं पुरुषप्रधानम् अयं सकाकुत्स्त इति प्रजज्ञे तस्येन्द्रकल्पस्य दुरासदस्य महानुभावस्य समीपमार्या आर्तातितूर्णं व्यसनाभिपन्ना जगामतारा परिविह्वलन्ती सा तं समासाद्य विशुद्धसत्त्वा शोकेन सम्भ्रान्तशरीरभावा मनस्विनी वाक्यमुवाच तारा रामं व्रणोत्कर्षणलब्धलक्ष्यं त्वमप्रमेयश्च दुरासदश्च जितेन्द्रियश्चोत्तमधार्मिकश्च अक्षय्यकीर्तिश्च विचक्षणश्च क्षितिक्षमावान् शतजोपमाक्षक त्वमात्तबाणासनबाणपाणिः महाबलः संहननोपपन्नः मनुष्यदेहाभ्युदयं विहाय दिव्येन देहाभ्युदयेन युक्तः येनैकबाणेन हतप्रियो मे तेनैव मां त्वं जहि सायकेन हतागमिष्यामि समीपमस्य नमामृते राम रमेत वाली स्वर्गेऽपि पद्मामलपत्रनेत्रः समेत्य सम्प्रेक्ष्य च मामपश्यन् न ह्येष उच्चावच ताम्रचूडाः विचित्रवेषाप्सरसो भजिष्यते स्वर्गेऽपि शोकं च विवर्णतां च मया विना प्राप्स्यति वीरवाली रम्ये नगेन्द्रस्य तटावकाशे विदेहकन्यारहितो यथा त्वं वेथ यावद्वनिता विहीनः प्राप्नोति दुःखं पुरुषः कुमारः तत्त्वं प्रजानं जहि मां न वाली दुःखं ममादर्शनजं भजेत यच्चापि मन्येत भवान् महात्मा
स्त्रीघात दोषो न भवेत्तु मह्यम् आत्मेयमस्येति च मां जहि त्वं न स्त्रीवद स्यान्मनुजेन्द्रपुत्र शास्त्रप्रयोगाद् विविधाच्च वेदात् आत्मा ह्यनन्यः पुरुषस्य दाराः दारप्रदानान्न हि दानमन्यते प्रदृश्यते ज्ञानवतां हि लोके त्वं चापि मां तस्य मम प्रियस्य प्रदास्यसे धर्ममवेक्ष्य वीर अनेन दानेन न लप्स्यसे त्वम् अधर्मयोगं मम वीरघातात् आर्तामनाथामपनीयमानाम् एवं विधामर्हसि मां निहन्तुम् अहं हि मातङ्गविलासगामिना प्लवङ्गमाना मृषभेण धीमता विना वरार्होत्तम हेम मालिना चिरं न शक्ष्यामि नरेन्द्र जीवितुम् इत्येवमुक्तस्तु विभुर्महात्मा तारां समाश्वास्य हितं बभाषे मा वीरभार्ये विमतिं कुरुष्व लोको हि सर्वो विहितो विधात्रा तं चैव सर्वं सुखदुःखयोगं लोको ब्रवीतेन कृतं विधात्रा त्रयो हि लोका विहितं विधानं नातिक्रमन्ते वशगाहितस्य प्रीतिं परां प्राप्स्यसि तां तथैव पुत्रस्तु ते प्राप्स्यति यौवराज्यम् धात्रा विधानं विहितं तथैव न शूरपत्न्यः परिदेवयन्ति आश्वासिता तेन तु राघवेण प्रभावयुक्तेन परन्तपेन सा वीरपत्नी ध्वनता मुखेन सुवेशरूपा विररामतारा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे सुग्रीवताराश्वासनं नाम चतुर्विंशः सर्गः।